శ్రీమన్నారాయణీయము 11వ దశకము హిరణ్యాక్ష హిరణ్యకశపుల ఉత్పత్తి. క్రమేణ సర్గే పరివర్ధమానే కదాపి దివ్యాసనకాదయస్తే భవద్విలోకాయ వికుంఠలోకం ప్రపేదిరే మారుతమందిరేశ. मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः. भवद्दिदृक्षून् भवनं विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषाञ्च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्. वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान्. कृष्ण तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षा खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या. प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगादीः. त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ. हिरण्यपूर्यः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः. उभौ भवन्नाथमशेषलोकं वृषान्यरुन्धां निजवासनान्धौ. तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्ज्य चचारगर्वात् विनदन् गदावान्. ततो जलेशात् सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश. హిరణ్యాక్ష హిరణ్యకశపుల ఉత్పత్తి అను 11వ దశకం సమాప్తము. హరే శ్రీనివాస.